अथ श्रीमद्भागवते प्रथमस्कन्धे अष्टमोऽध्याये कुन्तीस्तुतिः। कुन्त्युवाच नमस्ये पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूतानामन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नमज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनाममलात्मनां भक्तियोगविधानार्थं कथं पश्येम हि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रजे। यथा हृषीकेशखलेन देवकी कंसेन रुद्धाति चिरं शुचार्पिता विमोचिता हञ्च सहात्मजा विभो त्वजैव नाथेन मुहुर्विपद्गणात् विशान्महाग्नेः पुरुषाददर्शनादसत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विपदः सन्तु नः शश्वत्तत्र तत्र जगद्गुरो भवतो दर्शनं यत्स्यादपुनर्भवदर्शनं जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् नैवार्हत्यभिधातुं वै त्वामकिञ्चन गोचरम्। नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः। मन्ये त्वां कालमीशानमनादिनिधनं विभुं समञ्चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चिद्भगवंश्चिकीर्षितं तवेहमानस्य नृणां विडम्बनं न यस्य कश्चिद्दयितोऽस्ति कर्हिचिद्वेष्यश्च यस्मिन् विषमामतिर्नृणाम् जन्मकर्म च विश्वात्मन्नजस्याकर्तुरात्मनः तिर्यङ्ग्रीषिषु यादस्सु तदत्यन्तविडम्बनम् गोप्याददे त्वयि कृतागसिदाम तावद्याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रन्निनीय भयभावनया स्थितस्य सा मां विमोहयति भीरपि यद्बिभेति। केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाजे मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषां भारावतारणायान्ये भुवो नावयिवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भवेऽस्मिन् क्लिश्यमानानामविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितञ्जनाः त एव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्य नस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषान्न चान्यद्भवतः पदाम्बुजात्परायणं राजसु योजितां हसाम् केवयन्नामरूपाभ्यां यदुभिः सह पाण्डवाः
भवतो दर्शनं यर्हि हृषीकाणामिवेशितुः नेयं शोभिष्यते तत्र तथेदानीं गदाधरा त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदाः स्पृद्धाः सुपक्वौषधिविरुधः वनाद्रिनद्युदन्वन्तो ह्येधन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णिषु त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दग्धा गङ्गे वौघमुदन्वती श्रीकृष्ण कृष्ण सख वृष्णिषभावनिधृग्राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिलगुरो भगवन् नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।